अड़ियन दासन श्री श्रीमदे श्रीमदेव रामानुजायन नमः श्रीमदेव निगमान तमहा देशिकाये नमः श्री भूष्टु श्रीमान में कटनादार यह हरि मे सन्निधत्तां सदा हृदि सङ्कल्पकल्पफलदिकामवदीं क्षमायाः स्वेचा वराहमगिषिं सुलभानुगम्बां विश्वस्य मातरमगिञ्जनकामधेनुं विश्वं वराम शरणचरणं प्रवत्ये त्वां व्याहृदि प्रदमदप्रणवप्रियं ते संवेदयत्यगिलमुन्त्रगणस्तमेभ इत्थं प्रदीत विभवामि तरिष्वितानि स्तोतुं यदा वधवनेग इवार्हति त्वां नित्यं हिताहि तविपर्ययवत्ते त्वद्वीक्षणैकविनिबत्तय बहुव्यभाये मुक्ताक्षरैरकिल तारिणी मोदमाना मादस्तनन्दयधियं मयि वन्दयेताः सङ्कल्पकिङ्करचराचरचक्रवाळं सर्वादिशायिनमनन्दशयस्य पुंसः पूमानमात्म विभवै त्वमेका वाचामिरसि त्वमेकेन्सन् अडियेन् रामानुजदासन् अडियेन श्रीमते रामानुजाय नमः श्रीमती निगमान्तमहादेशिकाय नमः वेदस्तृणावती बिहारपरिष्टं दे विश्वं चराचरदया व्यदित्यमानम् अम्बत्वता श्रधया परिबोषयन्ति विश्वम्भरस्य दहिता असि तदेकनामा सर्वं सहित्य वनिरित्य चलेति मातः परेति विपुलेति वसुन्दरेति अन्यानि सान्यविमुखान्यपिता न नामान्यमूनी नामान्यमुनि गतयन्ति भवानुभवं तापान् क्षिपन् प्रसविता सुमनोगणानां प्रचायसीतलतल प्रदिशन् बला त्वत्सङ्गमाद्भवति साका सकाशदैरति गतो हरिचन्दनोऽसौ स्मेरेण भर्तितरसस्य मुखेन्दुना ते नि पन्दतां विजहतो निजया प्रकृत्या विश्रान्तिभूमिरसितत्वतरङ्गभक्ते पिलेव विष्णुजलते रपृदक् भवन्ति स्वाभाविके वसुमती मतिसुदिभिद्विभाव्ये पत्युर्महीं निभवतिं प्रतिपन्नवासां सङ्गे विमान वहनप्रदिमा समानाग स्तम्भेरमप्रदयोहन्ति जत्वाग संभावयन्मधुरिपुः प्रणयानुरोदात् वक्षस्थलेन वरुणालय राजगन्यां विश्वम्बरे बहुमुगप्रदिपन्नभोगा शेषात्मना तु भवतीं शिरसा तता हरियन् रामानुजदासन् हरि येन् रामानुजदासन् श्रीमतिरामानुजाय नमः इ श्रीभूस्तुति सेविकलां क्रीडा बराहदहिते कृतिनक्षिदीन्द्राः सङ्क्रन्दनस्तति तरे अभिति सामतिशः आमोदयन्ति भुवनान्यलिकाश्रितानाम् अम्बत्वदङ्कृशिरसां परिणामभेतैः भूतेषु यत् मानविशेषपात्रं होषं तदेव भजतीति विभवयन्तः भूतं प्रभूतगुणपञ्जगमाध्यमे प्रायो निदर्शनदय प्रतिपादयन्ति गान्धस्तवैषं करुणा जलति प्रजानाम् आज्ञातिलङ्गनवसातु भजात रोषगा अह्नाय विश्वजननी चमया मया भवत्या सर्वावकाहन सहा मुबयात्य वस्ताम् आश्वासनाय जगदां पुरुषे परस्मिन् आबन्नरक्षन दशामभिनेतुक मे अन्तर्हि ते तर्गुणातफला स्वभावात् औदन्वते पयसि मञ्जनमभ्यनैषिः पूर्वं वराघबभुषा पुरुषोत्तमेन प्रीतेन भोगि सतने समुदी क्षिदायाः पादाघता प्रलय वारितयस्तवासन् भुद्वाघमङ्गल पितेरुचितामृदङ्गागा व्योमातिलङ्गिनि विभो प्रलयाम्पुरासौ वेसंदले शैव माधुमसक्यमूर्ते सत्यसमुद्रवसने सरसैरकाशीः आनन्दसागर मपारमपाङ्गपादैः हरियेन् रामानुजदासन्